अथ नवमोऽध्यायः। अगस्त्य उवाच जटाकुण्डत आग्नेयदिग्दले संश्रितं महत् गयाकूपमिति ख्यातं सर्वाभीष्टफलप्रदं यत्र स्नात्वा च दत्त्वा च यथाशक्त्या जितेन्द्रियः सर्वकाममवाप्नोति श्राद्धं कृत्वा द्विजोत्तमः। नरकस्थाश्च ये केचित् पितरश्च पितामहाः विष्णुलोके तु गच्छन्ति तस्मिन् श्राद्धे कृते तु वै। तस्मिन् श्राद्धे कृते विप्र पितॄणाम् अनृणो भवेत्। शक्तिभिः पिण्डदानं तु सयवैः पायसेन च कर्तव्यं ऋषिनिर्दिष्टं पिण्याकेन गुडेन वा। श्राद्धं तत्तीर्थके प्रोक्तं पितॄणां तुष्टिकारकम्। तत्र श्राद्धं प्रकर्तव्यं नरैः श्रद्धासमन्वितैः तुष्यन्ति पितरस्तेषां तुष्टाः स्युः सर्वदेवताः। तुष्टेषु पितृषु श्रीमान् जायते पुत्रवांस्तथा श्राद्धेन पितरस्तुष्टाः प्रयच्छन्ति सुतान् बहून्। श्रियं च विपुलान् भोगान् श्राद्धकृद्भ्यो न संशयः। तस्मादत्र विधानेन विधातव्यं प्रयत्नतः। श्राद्धं श्रद्धायुतैः सम्यग् अभीष्टफलकाङ्क्षिभिः गयाकूपे विशेषेण पितॄणां दत्तमक्षयम्। सोमवारेण संयुक्ता अमावास्या यदा भवेत् तत्रानन्तफलं श्राद्धं पितॄणां दत्तमक्षयम्। अन्यदा सोमवारेण तत्र श्राद्धं विधानतः पितृसन्तोषदं नित्यं तत्र दत्ताक्षयो भवेत्। तत्र पूर्वदिशा भागे तीर्थं सर्वोत्तमोत्तमं पिशाचमोचनं नाम विद्यते च फलप्रदम्। तत्र स्नात्वा च दत्त्वा च पिशाचो नैव जायते। तत्र स्नानं तथा दानं श्राद्धं चैव विशेषतः कर्तव्यं च प्रयत्नेन नरैः श्रद्धासमन्वितैः। मार्गशीर्षे शुक्लपक्षे चतुर्दश्यां विशेषतः स्नानं तत्र प्रकर्तव्यं पिशाचत्वविमुक्तये। तत्सन्निधौ पूर्वभागे मानसं नामतः तीर्थं पुण्यनिवासाग्र्यं स्नातव्यं च विशेषतः। तत्र स्नानेन दानेन सर्वान् कामान् अवाप्नुयात्। नानाविधानि पापानि मेरुतुल्यानि वै पुनः। तत्र स्नानात् क्षयं यान्ति नात्र कार्या विचारणा। यत्किञ्चित् विद्यते पापं मानसं कायिकं तथा वाचिकं च तथा पापं स्नानतो विलयं व्रजेत्। प्रौष्ठपद्यां सदा कार्या पौर्णमास्यां विशेषतः यात्रा तस्य नृभिर्विप्र पुण्यवद्भिः क्रियापरैः। तस्माद् दक्षिणदिग्भागे वर्तते सुकृतैकभूः तमसा नाम तटिनी महापातकनाशिनी। यत्र स्नानं तथा दानं सर्वपापहरं सदा। यस्यास्तटे तथा रम्ये सर्वदा फलदायके। नानाविधानि स्थानानि मुनीनां भावितात्मनां। माण्डव्यस्य मुने स्थानं वर्तते पापनाशनं। यस्यास्तीरे मुनिश्रेष्ठ सर्वत्र सुमनोहरम्। तस्याश्रमपदं रम्यं नानावृक्षमनोहरं। यस्मात् स्थानात् समुद्भूता तमसा सुतरङ्गिनी। तद्वनं पुण्यमधिकं
पावनं पदमुत्तमं यस्य दर्शनतो नृणां सर्वपापक्षयो भवेत् प्रफुल्लनानाविधगुल्मशोभितं लताप्रतानावनतं मनोहरं विरूढपुष्पैः परितः प्रियङ्गुभिः सुपुष्पितैः कण्टकितैश्च केतकैः तमालगुल्मैर्निशितं सुगन्धिभिः सकर्णिकारैर्बकुलैश्च सर्वतः अशोकपुन्नागवरैः सुपुष्पितैः द्विरेफमालाकुलपुष्पसञ्चयैः कचित् प्रफुल्लाम्बुजरेणुभूषितैः विहङ्गमैश्चारुफलप्रचारिभिः विनादितं सारसमुत्कुलादिभिः प्रमत्तदात्यूहकुलैश्च वल्गुभिः क्वचिच्च चक्राह्वरवोपनादितं क्वचिच्च कादम्बकदम्बकैर्युतं क्वचिच्च कारण्डवनादनादितं क्वचिच्च मत्तालिकुलाकुलीकृतम् मदाकुलाभिर्भ्रमरीभिरारान्निषेवितं चारु सुगन्धिपुष्पवत् क्वचिच्च पुष्पैः सहकारवृक्षैर्लतोपगूढैस्तिलकद्रुमैश्च प्रहृष्टनानाविधपक्षिसेवितं प्रमत्तहारीतकुलोपनादितं समन्ततः सुन्दरदर्शनीयतां समुद्वहत्तद्वनमुल्लसन्महत् निबिडनिचुलनीलं नीलकण्ठाभिरामं मदमुदितविहङ्गीवृन्दनादाभिरामं कुसुमिततरुशाखालीनमत्तद्विरेफं नवकिसलयशोभाशोभितं सत्फलाढ्यम् इत्यादि बहुशोभाढ्यं सर्वदिक्षु मनोहरं यत्र माण्डव्यमुनिना तपस्तप्तं महत् किल यत्प्रभावादभूत्तीर्थं पावनं तत्सदा महत् तत्पूर्वं गौतमस्य ऋषेराश्रमं पावनं महत् तत्पूर्वं च वनस्य ऋषेः पराशरमुनेरिदं प्रथमं ते मुनिश्रेष्ठ पितुः किल तपोनिधेः नानाविधानि तीर्थानि चाश्रमाश्चैव सर्वशः वर्तते तापसानां च यस्यास्तीरे समन्ततः तमसा नाम सा ज्ञेया वर्तते तटिनी शुभा यज्ञयूपान् समुत्खाय शोभिता बहुशोभितः तत्र स्नानेन दानेन श्राद्धेन च विशेषतः सर्वकामार्थसिद्धिः स्यान्नात्र कार्या विचारणा मार्गशीर्षे शुक्लपक्षे पंचदश्यां विशेषतः स्नानं तस्य फलप्राप्तिदायकं सर्वदा नृणां तस्मादत्र प्रकर्तव्यं स्नानं निर्मलमानसैः प्रयत्नतो मुनिश्रेष्ठ सर्वकामार्थसिद्धिदम् अतः परं प्रवक्ष्यामि तमसा परमं शुभं सीताकुण्डमिति ख्यातं श्रीदुग्धेश्वरसन्निधौ भाद्रे शुक्लचतुर्थ्यां तु तस्य यात्रा शुभावः सर्वकामार्थसिद्ध्यर्थं पूज्यो विघ्नेश्वरस्तथा तस्य स्मरणमात्रेण सर्वविघ्नविनाशनं तस्माद् दक्षिणदिग्भागे भैरवो नाम नामतः यं दृष्ट्वा सर्वपापेभ्यो मुच्यते नात्र संशयः रक्षितो वासुदेवेन क्षेत्ररक्षार्थमादरात् तस्य पूजा विधातव्या प्रयत्नेन यथा विधि मनोभीष्टफलप्राप्तिर्भैरवस्य सदादरात् मार्गशीर्षस्य कृष्णाष्टम्यां तस्य निर्मिता
यात्रा संवत्सरी तत्र सर्वकामार्थसिद्धये पशुपहार संभूतिः कर्तव्यं पूजनं जनैः सर्वकामफलप्राप्तिर्जायते नात्र संशयः निर्विघ्नं तीर्थवसतिः भैरवस्य प्रसादतः जायते तेन कर्तव्या पूजा तस्य प्रयत्नतः एतस्मिन्नुत्तरे भागे रम्यं भरतकुण्डकं यत्र स्नात्वा नरः पापैः मुच्यते नात्र संशयः तत्र स्नानं तथा दानं सर्वमक्षयतां व्रजेत् अन्नं बहुविधं देयं वासांसि विविधान्यपि यत्नतो देवताः पूज्याः वस्त्रादिभिरलङ्कृतैः नन्दिग्रामे वसन् पूर्वं भरतो रघुवंशजः रामचन्द्रं हृदि ध्यायन् निर्मलात्मा जितेन्द्रियः ततस्थित्वा प्रजाः सर्वा ररक्ष क्षितिवल्लभः तत्र चक्रे महत्कुण्डं भरतो नाम भूपतिः राममूर्तिं च संस्थाप्य चचार विजितेन्द्रियः तत्कुण्डे सुमहत्पुण्यं नानापुण्यसमन्वितं कुमुदोत्पलकल्हार पुण्डरीकसमन्वितं हंससारसचक्राह्व विहङ्गमविराजितम् उद्यानपादपच्चाया सच्चायममलं सदा तत्र स्नानं महापुण्यं प्रमोदानन्दनिर्मलं तत्र स्नानं तथा श्राद्धं पितॄनुद्दिश्य कुर्वतः पितरस्तस्य तुष्यन्ति तुष्टाः स्युः सर्वदेवताः स्वर्णं चान्नं विधानेन दातव्यं च विजन्मने श्रद्धापूर्वकमेतत्तु कर्तव्यं प्रयतैर्नरैः तत्पश्चिमदिशा भागे जटाकुण्डमनुत्तमं यत्र रामादिभिः सर्वैः जटा परिहृता निजाः जटाकुण्डमिति ख्यातं सर्वतीर्थोत्तमोत्तमं यत्र स्नानेन दानेन सर्वान् कामान् अवाप्नुयात् पूर्वकुण्डेषु सम्पूज्यो भरतः श्रीसमन्वितः जटाकुण्डेषु सम्पूज्यौ ससीतौ रामलक्ष्मणौ चैत्रकृष्णचतुर्दश्यां यात्रा संवत्सरी भवेत् इति परमविधानै पूजयेद् रामसीते तदनु भरतकुण्डे लक्ष्मणं च प्रपूज्य विधिवदमृतकुण्डे द्वन्द्वसम्मज्जनेन वसति सुकृतिमूर्तिर्वैष्णवं तत्र लोके इति श्रीस्कान्दे महापुराणे एकाशीतिसाहस्र्यां संहितायां द्वितीये वैष्णवखण्डे अयोध्यामाहात्म्ये गयाकूपपिशाचमोचन मानसतीर्थ तमसा नदी माण्डव्याद्याश्रम सीताकुण्ड दुग्धेश्वर भैरव भरतकुण्ड जटाकुण्ड माहात्म्यवर्णनं नाम नवमोऽध्यायः।